नमस्सर्वेभ्यः। अद्य परमलघुमञ्जूषायाः पञ्चमः पाठः, मार्च् मासस्य 13 दिनाङ्कः। अद्यापि शक्तिलक्षणविचारम् अनुवर्तयामः। आदौ मङ्गलम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। शिवं नत्वा हि नागेशेनानिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। परमलघुमञ्जूषायां प्रथमं शक्तिनिरूपणाख्यं प्रकरणं। तत्रादौ नागेशभट्टः स्फोटप्रभेदान् कथयति। शक्तिः नाम पदपदार्थयोः सम्बन्धः, वाच्यवाचकभावः इत्यपि उच्यते। तत्र वाचकं पदं, वाच्यः अर्थः। किं पदं वाचकम् इत्यत्र स्फोटाख्यं, स्फोटाख्यस्य शब्दस्य वाचकत्वेन अङ्गीकारः अस्ति वैयाकरणसिद्धान्ते। स्फुटति अर्थः अस्मादिति स्फोटः वाचकशब्दः। अतः आदौ स्फोटस्य प्रभेदान् प्रदर्शयति। तत्र 8 प्रभेदाः विद्यन्ते। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति। तत्र प्रत्येकं जातिव्यक्तिभेदेन द्वेधा विभागः। ततश्च 6 स्फोटाः। अखण्डपदस्फोटः, अखण्डवाक्यस्फोटश्चेति 8 स्फोटाः। तत्र अखण्डवाक्यस्फोटस्यैव मुख्यं वाचकत्वम्। अन्ये सर्वेपि विभागाः, वाक्ये पदविभागाः, पदे च प्रकृतिप्रत्ययादिविभागः काल्पनिकः इति प्रतिपाद्य, एवं यः वाचकः स्फोटाख्यः शब्दः सः प्रमाणं। प्रत्यक्षानुमान उपमानशब्दाः प्रमाणानि इति न्यायसूत्रेऽप्युच्यते। एवञ्च शब्दः प्रमाणत्वेन स्वीक्रियते। प्रमाणं नाम प्रमाज्ञानस्य करणम्। अतः ज्ञानम् उत्पादयति सः शब्दः इति कारणेन तस्य प्रमाणत्वम्। तत्रापि आप्तवाक्यं यः शब्दः स एव प्रमाणम् इत्यपि अङ्गीक्रियते नैयायिकैः। तेन शब्देन यद् ज्ञानम् उत्पाद्यते तस्य शाब्दबोधः इति नाम। एवं शब्दः प्रमाणं नाम करणं, तज्जन्यं ज्ञानं शाब्दबोधः। कथं भवति शाब्दबोधः? शब्दात् अर्थस्य बोधः कथं भवति इति चेत् वृत्तिविशिष्टज्ञानं तत्र हेतुः इत्युच्यते। तद्धर्मावच्छिन्न निरूपित शब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टज्ञानं हेतुः इति। वृत्तिविशिष्टज्ञानेन शाब्दबोधः भवति। वृत्तिः नाम पदपदार्थयोः सम्बन्धः, तद्विशिष्टं यज्ञानं। ज्ञाने वृत्तिवैशिष्ट्यं सम्बन्धद्वयेन प्रतिपादितम्। एकं तु स्वविषयक उद्बुद्ध संस्कार समानाधिकरण्यं, तथैव स्वविषयक पदज्ञानम्। एवञ्च पूर्वं शक्ति वृत्तिग्रहणे जाते तद्विषयकः संस्कारः यत्र उद्बुद्धः भवति, तस्य पदस्य च ज्ञानं यत्र भवति तत्र वृत्तिविशिष्टज्ञानं भवति। तेनैव शाब्दबोधः। अत एव अगृहीतवृत्तिकस्य वा विस्मृतवृत्तिकस्य वा शाब्दबोधो न भवति इत्यादि प्रतिपादितम्। पुनश्च एषा वृत्तिः इति या उच्यते सा त्रिविधा। शक्तिः, लक्षणा, व्यञ्जना इति तिस्रः वृत्तयः सन्ति। एतासां तिसॄणामपि प्रतिपादनं प्रत्येकं प्रकरणे परमलघुमञ्जूषायां क्रियते। आदौ शक्तिः। शक्तेः लक्षणं प्रतिपादयितुं प्रवृत्तः नागेशः। तत्र तार्किकाः वदन्ति ईश्वरेच्छा शक्तिः। अस्मात् पदात् अयमर्थो बोद्धव्यः इति। ईश्वरेच्छा, सा इच्छा एव शक्तिः, सैव संकेतः सम्बन्धः। अतः शक्तिः, संकेतः, सम्बन्धः इत्येतयोः समानार्थकतां पर्यायत्वं वा तार्किका अङ्गीकुर्वन्ति। सा च शक्तिः ईश्वरेच्छारूपा इति प्रतिपादयन्ति। किन्तु तत् न युज्यते।
यतोहि इच्छा सम्बन्धः न इच्छायाः सम्बन्धत्वा सम्भवात् यतोहि वृत्तिः शक्तिः काचित् वृत्तिः सा च पदपदार्थयोः सम्बन्धः सम्बन्धश्च कीदृशः सम्बन्धस्तु सम्बन्धिद्वय भिन्नत्वे सति द्विष्ठत्वे सति आश्रयतया विशिष्टबुद्धिनियामकः इत्युच्यते अतः सम्बन्धिद्वय भिन्नम् उभयोः सम्बन्धिनोः यत् वर्तते किंच यत्र आश्रयतया विशिष्टां बुद्धिं नियामयति स एव सम्बन्धः यथा घटवद् भूतलम् इत्यत्र संयोगः सम्बन्धः सः घटभिन्नः भूतलभिन्नः किन्तु घटनिष्ठः तथैव भूतलनिष्ठः द्विष्ठः आश्रयतया घटनिरूपितः यः संयोगः तदाश्रयः भूतलम् इत्येवं रूप विशिष्टबुद्धिनियामकोऽपि भवति तादृशः एव सम्बन्धः इच्छा तु सम्बन्धः भवितुं नार्हति यतोहि यथा घटवद् भूतलम् इत्यत्र घटेऽपि संयोगः भूतलेऽपि संयोगः इत्युच्यते अत्र घटपदार्थे घटशब्दघटपदार्थयोः घटशब्दः इच्छावान् इति वा घटपदार्थः इच्छावान् इति वा व्यवहारः नास्त्येव इच्छा घटेऽपि नास्ति घटशब्देऽपि नास्ति घटपदार्थेऽपि नास्ति इत्यतः सम्बन्धत्व असम्भवः इति तार्किकमतं निराकृतम् तर्हि का नाम शक्तिः इति चेत् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः वाच्यवाचकभावा परपर्याया इति उच्यते सो शक्ति इज अ सम्बन्ध which is also known as वाच्यवाचकभाव अयं सम्बन्धः पदे अपि भवति पदार्थेऽपि भवति यथा घटपदे वाच्यवाचकभावसम्बन्धः अस्ति यथा संयोगः घटे भूतले च एवं वाच्यवाचकभावरूपः सम्बन्धः घटे घटशब्देऽपि अस्ति घटपदार्थे अपि विद्यते द्वाभ्यामपि भिन्नः आश्रयतया घटनिरूपितः यः घटपदार्थनिरूपितः यः वाच्यवाचकभावः तदाश्रयः घटशब्दः इत्येवम् आश्रयतया विशिष्टबुद्धिनियामकत्वमपि अस्ति इत्यतः पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः सा च वाच्यवाचकभावा परपर्याया पुनश्च संकेतः सम्बन्धः इति तार्किकैः शक्तेः पर्यायत्वेन उक्तं तत्तु तद्वयमपि भिन्नमेव इत्यपि प्रतिपादयति नागेशः संकेतः शक्तिग्राहकः न तु शक्तिरेव so sanketa is not shakti itself it is something which helps us understand or perceive shakti is not directly perceivable okay shakti साक्षात् ज्ञातुं न शक्यते अतः शक्तिग्राहकः अस्य पदस्य अस्मिन् अर्थे शक्तिः अयमर्थः अस्य पदस्य शक्यः इत्येवं शक्तिग्राहकः that which helps us understand the shakti or perceive the shakti is sanketa sacha evam it is just an indicator yatha ghata shabdasya कपालद्वय संयुक्ते पदार्थे शक्तिः अथवा अयं पदार्थः यः दृश्यते घटरूपः सः घट इति पदवाच्यः इत्येवम् इतरेतर अध्यासः एव संकेतः एकस्मिन् अन्यधर्मारोपः अध्यासः इत्युक्तं पुनः अद्यापि दृश्यते कथं पदपदार्थयोः परस्परं तादात्म्यम् इति एवं शक्तिग्राहकः इतरेतराध्यासरूपः संकेतः अध्यासमूलकं तादात्म्यं यद्वर्तते शब्द अर्थयोः स एव सम्बन्धः एवञ्च सम्बन्धद्वयम् अत्र उच्यते आदौ शक्तिः पदपदार्थयोः सम्बन्धः अस्ति शक्तेः कार्यजनने कार्यं नाम बोधः बोधजनने अपरः एकः सम्बन्धः अपेक्ष्यते यथा दीपे वस्तुप्रकाशक शक्तिः वर्तते शक्तिस्तु अस्ति किन्तु दीपे वस्तुप्रकाशक शक्तिः अस्ति इति अस्माभिः ज्ञातुं न शक्यते कदा ज्ञायते यदा तु कार्यं जायते वस्तुप्रकाशः वस्तुप्रकाशश्च कदा भवति यदा आलोकविषयसम्बन्धः आलोकः नाम दृष्टिः दृष्टेः विषयेण सह सम्बन्धः यदा भवति तदा दीपगता वस्तुप्रकाशकशक्तिः अस्माभिः अनुमीयते
सर्वत्रापि शक्तिः अनुमानगम्या तदेव भर्तृहरेः कारिकया अपि उक्ता उपकारस्य यत्र अस्ति धर्मस्तत्र अनुगम्यते शक्तीनामप्यसौ शक्तिः गुणानामप्यसौ गुणः उपकारः नाम सम्बन्धः तादात्म्यरूपः सम्बन्धः यत्र अस्ति पदपदार्थयोः तत्र धर्मः नाम शक्तिः अस्य पदस्य अस्मिन् अर्थे शक्तिः इत्येवं शक्तिरूपः धर्मः अनुगम्यते अनुमानेन ज्ञायते कार्यं दृष्ट्वा शक्तिः तत्र अनुमीयते शक्तीनामप्यसौ असौ नाम उपकारः सः तादात्म्यसम्बन्धः एव शक्तीनामपि शक्तिः नाम शक्तीनां कार्यजनने बोधजनने शक्तेः बोधजनने तादात्म्यमेव उपकारः सम्बन्धः आवश्यकः इति प्रतिपादितम् एवं च शक्तिः पदपदार्थयोः सम्बन्धः वाच्यवाचकभावापरपर्याय शक्तिग्राहकः इतरेतराध्यासः संकेतः इतरेतर अध्यासमूलकं तादात्म्यं सम्बन्धः शक्तेः कार्यजनकत्वे नाम बोधजनकत्वे सम्बन्धः तादात्म्यरूपः सम्बन्धः आवश्यकः इत्येतत् सर्वं गतवर्गे प्रतिपादितम्. Any questions with what we did last class? किञ्चित् मूलं पठित्वा अग्रे गच्छामः. गतवर्गे यत् पठितं तत् सा च वृत्तिस्त्रिधा शक्तिर्लक्षणा व्यञ्जना च तत्र शक्तिः कः पदार्थः इति चेत् अत्र तार्किकाः अस्मात् शब्दादयमर्थो बोद्धव्यः इत्याकारा इदं पदम् इमम् अर्थं बोधयतु इत्याकारा वा ईश्वरेच्छा शक्तिः लाघवात् सैव संकेतः सम्बन्धः शक्तेः यद्यपि विषयत्वलक्षणसम्बन्धः पदे अर्थे बोधे च तथापि बोधनिष्ठजन्यतानिरूपितजनकतावत्वेन शक्तिविषयो वाचकः पदजन्यबोधविषयत्वेन शक्तिविषयो वाच्यः इति नातिप्रसङ्गः यद्यपि प्रथमं शक्तिग्रहः वाक्ये एव तथापि आवाप उद्वापाभ्यां शास्त्रकृत् कल्पिताभ्यां तत्तत्पदशक्तिग्रहः इत्याहुः. एतत् सर्वमपि तार्किकमतं तन्न इच्छायाः सम्बन्धिनोः आश्रयता नियामकत्वाभावेन सम्बन्धत्वा सम्भवात् सम्बन्धो हि सम्बन्धिद्वय भिन्नत्वे सति द्विष्ठत्वे च सति आश्रयतया विशिष्टबुद्धिनियामकः इति अभियुक्तव्यवहारात् यथा घटवद्भूतलम् इत्यादौ संयोगरूपः सम्बन्धः सम्बन्धिभ्यां भिन्नः द्विष्ठः घटनिरूपितसंयोगाश्रयो भूतलम् इति विशिष्टबुद्धिनियामकश्च नात्र तथा घटशब्दः इच्छावान् तदर्थो वा इच्छावान् इति व्यवहारः. तस्मात् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः वाच्यवाचकभावापरपर्याया तद्ग्राहकञ्च इतरेतर अध्यासमूलकं तादात्म्यं तदेव सम्बन्धः उभयनिरूपित तादात्म्यवान् उभयः इति अर्थपदयोः व्यवहारात् शक्तेरपि कार्यजनकत्वे सम्बन्धस्यैव नियामकत्वात् दीपादिगत प्रकाशकत्वशक्तौ अपि आलोकविषयसम्बन्धे सत्येव वस्तुप्रकाशकत्वं नान्यथा इति दृष्टत्वात्. तदुक्तं हरिणा उपकारस्य यत्र अस्ति धर्मस्तत्रानुगम्यते शक्तीनामप्यसौ शक्तिः गुणानामप्यसौ गुणः इति. उपकारः उपकार्य उपकारयोः बोधशक्त्योः उपकारस्वभावः सम्बन्धः यत्र अस्ति तत्र धर्मः शक्तिरूपः कार्यं दृष्ट्वा अनुमीयते. असौ सम्बन्धः शक्तीनामपि कार्यजनने उपकारकः गुणानामपि द्रव्याश्रितत्वनियामकः इति हेलाराजः. स सम्बन्धः नाम तादात्म्यरूपः सम्बन्धः पदे वाक्ये च पदस्यापि वाचकत्वं वाक्यस्यापि पदे अपि शक्तिग्रहः भवति वाक्ये अपि भवति. तदाह न्यायभाष्यकारः समयज्ञानार्थं चेदं
पदलक्षणाया वाचो अन्वाख्यानं व्याकरणं वाक्यलक्षणाया वाचो अर्थलक्षणम् इति। एवं पदशास्त्रं नाम व्याकरणं पदे शक्तिग्राहकं, वाक्यशास्त्रं नाम मीमांसाशास्त्रं वाक्ये शक्तिग्राहकम्। अनेन पदेषु इव वाक्येष्वपि ईश्वरसमयः इति स्पष्टमेव उक्तम्। तस्मात् इतरेतराध्यासः संकेतः तन्मूलकं तादात्म्यं च सम्बन्धः इति संघातार्थः। So this line is important. Here he is defining sanketa and sambandha separately. He defined shakti earlier. Shakti hi padapadaर्थयोः सम्बन्धान्तरं वाच्यवाचकभावापरपर्याय। इतरेतर अध्यासः संकेतः तन्मूलकं तादात्म्यं च सम्बन्धः इति संघातार्थः। तदुक्तं पातञ्जलभाष्ये संकेतस्तु पदार्थयोः इतरेतराध्यासरूपः स्मृत्यात्मकः योऽयं शब्दः सोऽर्थः योऽर्थस्य शब्दः इति। स्मृत्यात्मकः इत्यनेन ज्ञातस्यैव संकेतस्य शक्तिबोधकत्वं दर्शितम्। उक्तः ईश्वरसंकेतः एव शक्तिः इति नैयायिकमतं न युक्तम्। अयमेतत् अयमेतच्छक्यः अत्रास्य शक्तिः इत्यस्य संकेतस्य शक्तितः पार्थक्येन प्रसिद्धत्वात्। So this is sanketa, अत्रास्य शक्तिः. So within the sanketa you are indicating the shakti. अतः शक्तिग्राहकः संकेतः न तु शक्तिरेव। अत एव न्यायवाचस्पत्ये उक्तं स्वर्गादिभुवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतः संकेतः तद्व्यवहाराच्च अस्मदादीनामपि सुग्रहः तत्संकेतः इति। एतावद् अधीतं। तस्य च तादात्म्यस्य निरूपकत्वेन विवक्षितः अर्थः शक्यः आश्रयत्वेन विवक्षितः शब्दः शक्तः इत्युच्यते। इदानीं शक्यं नाम किं, शक्तः कः इति वक्तव्यं। पूर्वं तार्किकैः यदुक्तं तद्दृष्टं। शक्तेः विषयता संबंधः पदे अर्थे बोधे च। तत्र बोधनिष्ठाया जन्यता तज्जनकतावत्वेन शक्तिविषयः शब्दः शक्तः। बोध पदजन्यः यः बोधः तद्विषयत्वेन शक्तिविषयः शक्यः नाम अर्थः इति उक्तं। तत्तु तार्किकमतानुगुणम्। अस्मन्मतानुगुणं शक्यः शक्तः इत्यस्य कः किं लक्षणम् इति उच्यते। तस्य च तादात्म्यस्य तादात्म्यरूपः सम्बन्धः अस्ति। निरूपकत्वेन विवक्षितः अर्थः शक्यः। अतः तादात्म्यनिरूपकः अर्थः शक्यः। तादात्म्याश्रयः आश्रयत्वेन विवक्षितः शब्दः शक्तः इत्युच्यते। शक्तिः सम्बन्धः, तत्र शक्तं पदम् अथवा शक्तः शब्दः, शक्यः अर्थः। शब्दार्थयोः तादात्म्यादेव। So because of the तादात्म्य between shabda and artha, श्लोकम् अशृणोत् अथ अर्थं शृणोति, अर्थं वदति इत्यादि व्यवहारः। श्लोकम् अशृणोत्, श्लोकः शब्दरूपः, तस्य श्रवणं शक्यते। अथ अर्थं शृणोति, अर्थं कथं शृणोति? अर्थः पदार्थः, तस्य उच्चारणत्वरूपधर्मः नास्ति। So a padartha cannot be heard, it is only a shabda which can be heard. तथापि अर्थं शृणोति, अर्थं वदति इत्यादि व्यवहारः दृश्यते। एवं शब्दधर्मः श्रवणरूपः धर्मः अथवा श्रवणविषयत्वं शब्दे एव भवति। एवञ्च वाग्विषयत्वं वदति इत्यत्र उच्चारणविषयत्वमपि शब्दे एव भवति। तथापि अर्थं शृणोति, अर्थं वदति इत्यादि व्यवहारः तदेव तादात्म्यम्। So what we call tadatmya is that anyasmin anyadharmaropah. So the dharma which is exclusive to shabda, which is being heard or being spoken, is exclusive to shabda. Tathapi tasya dharmasya arthe api aropah kriyate. तदेव तन्मूलकमेव तादात्म्यं. That is why we say शब्दार्थयोः तादात्म्यं। वस्तुतः भेदे सत्यपि तादात्म्यं दृश्यते। ओम इत्येकाक्षरं ब्रह्म, ओम इति एकाक्षरं ब्रह्म, ब्रह्म इति पदार्थः, ओम इति पदम्,
पदपदार्थयोः अत्र समानाधिकरण्यं दृश्यते. So you are saying that the shabda itself is Brahma. पदार्थ ओमिति एकाक्षरं ब्रह्म रामेति द्व्यक्षरं नाम मानभङ्गः पिनाकिनः राम. So these two letters mean पिनाकिनः मानभङ्गः धनुर्भङ्गः शिवधनुः भग्नः रामेण. अतः राम इति द्व्यक्षरं नाम पिनाकिनः मानभङ्गः. अत्रापि शब्दस्य अर्थस्य च तादात्म्यं दृश्यते. So all these are examples where we commonly have reference where shabda and artha, the difference is not seen at all. व्यवहारे सह भेदः न दृश्यते. यद्यपि वस्तुतः शब्दस्य अर्थस्य च भेदः अस्ति इति ज्ञायते तथापि तादात्म्य व्यवहारः अभेदः इव व्यवहारः दृश्यते. वृद्धिरादैच् वृद्धिः पदम् आदैच् इति अर्थः. वृद्धिरादैच् इति शक्तिग्राहक श्रुति स्मृति विषये. So you have ओमित्येकाक्षरं ब्रह्म रामेति द्व्यक्षरं नाम वृद्धिरादैच् इत्यादि श्रुति स्मृति विषये समानाधिकरण्येन प्रयोगः. समानाधिकरण्यं कुत्र भवति यत्र अभेदः इत्युक्ते अधिकरणं समानं भवति तत्रैव समानाधिकरण्येन प्रयोगः. किन्तु शब्दस्य अर्थस्य च सर्वत्र समानाधिकरण्यं दृश्यते. तत्र कारणं तादात्म्यमेव. किं तत् तादात्म्यं? तादात्म्यं च तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वं. भिन्नत्वे सति शब्दः अर्थः भिन्नः तथापि अभेदेन प्रतीयमानत्वं. It appears as if it is the same. यद्यपि भेदः अस्ति तथापि अभिन्नः इव यदृश्यते तदेव तादात्म्यं. भेदाभेद समनियतं. भेद अभेद समनियतम्. अभेदस्य अध्यस्तत्वाच्च न तयोर्विरोधः. कथं भवति भेदः अभेदः इति परस्परं विरुद्धं. विरुद्धधर्मयोः एकत्र समन्वयः कथम् इति चेत् एकं वास्तविकम् अपरम् अध्यस्तं. भेदः वास्तविकः अभेदः अध्यस्तः. अध्यस्तः नाम आरोपितः. It is not really the same. We are making an आरोप. एकस्मिन् इतरधर्म आरोपः. So शब्दे अर्थधर्मस्य आरोपो वा अर्थे शब्दधर्मस्य आरोपः वा क्रियते तदेव तादात्म्यम् इत्युच्यते. Yes, प्रश्नः अस्ति वा रतंभरा? तादात्म्यं च तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वम् इति भेदाभेदसमनियतम्. अभेदस्य अध्यस्तत्वाच्च न तयोर्विरोधः. यत्तु तार्किकाः अत्र तार्किकानां काचित् आपत्तिः प्रदर्श्यते. शब्दार्थयोः तादात्म्यस्वीकारे शब्दार्थयोः तादात्म्यस्वीकारे मधु शब्दोच्चारणे मुखे माधुर्यरसास्वादापत्तिः. यथा यदि शब्दस्य अर्थस्य च तादात्म्यं स्वीक्रियते तर्हि किं भवति? यदि शब्दः अर्थश्च समानम् इत्युक्ते अभेदः अस्ति इति स्वीक्रियते तर्हि मधुशब्दोच्चारणे मुखे माधुर्यरसास्वादापत्तिः. यदा मधु इति शब्दः उच्चार्यते तत्र अर्थस्यापि प्रतीतिः यदि स्यात् तर्हि माधुर्यरसः मुखे अनुभूयेत. वह्नि शब्दोच्चारणे मुखे दाहापत्तिः. यदा वह्निः अथवा अग्निः इति उच्चार्यते तदा वह्निगतः दाहः अपि अनुभूयेत. यदि पदपदार्थयोः अभेदः तादात्म्यं यत्र भेदनियतो वा तद् अभेदः इति स्वीक्रियते तर्हि पदार्थस्य अनुभवः यथा मधुशब्दोच्चारणे मुखे माधुर्यरसास्वादापत्तिः वह्निशब्दोच्चारणे मुखे दाहापत्तिः इत्याहुः तन्न भेदाभेदस्य उपपादितत्वात्. already told that abheda is only आरोप. वस्तुतः अभेदः न. पदं भिन्नं अर्थः भिन्न एव. अतः तत् कार्यं न भवति. अभेदः प्रतीयमानः इत्येव उच्यते न तु वास्तविकः अभेदः. वस्तुतः
And actually even there it is not, there is something more important. Bauddhaha eva arthaha shakyah padamapi sphotatmakam prasiddham tayostadatmyam. Pada arthayostadatmyam ityukte kasya padasya kasya arthasya. Padam idanim ekam tu sphotarupah shabdah bhavati, anantaram dhvanyatmakah shabdah, that we directly hear. So we will see later in the Sphota Nirupana that what we call as Sphota, what the Vaiyakaranas theorize as Sphota is not the Dhvanyatmaka Shabda, not the direct, the sounds that we hear. That is not what we call Sphota. Okay, that is only the Vaikhari. Vachaha बहवः प्रभेदाः सन्ति परा पश्यन्ति मध्यमा वैखरी तत्र स्थूलतमा वैखरी, the one which is actually heard is the वैखरी वाक्. वैखरी वाचः स्फोटत्वं नाङ्गीक्रियते वैयाकरणैः. स्फोटः नाम कः इति अग्रे पश्यामः. तस्य स्फोटरूपस्य पदस्य बौद्धः अर्थः. So the padartha is also not the real padartha, it is the bauddhaha arthaha, that which is existent in the buddhi and not the physical meaning of or the physical padartha. Okay, vastutaha bauddha eva arthaha shakyah paramapi sphotatmakam prasiddham tayoho tadatmyam. So tadatmyam bauddha bauddhasya arthasya sphotasya padasyaiva न तु ध्वन्यात्मकस्य शब्दस्य वस्तु रूपस्य अर्थस्य वा. तत्र बौद्धे वह्न्यादावर्थे दाहादि शक्तिमत्वाभावात्. बौद्धः यः वह्निः, so the meaning of fire which exists within the mind, तत्र दाहक शक्तिः नास्ति. पदार्थे वस्तुरूपः यः वह्निः तस्यैव दाहादि शक्तिमत्वं, न तु बौद्धस्य वह्नि पदार्थस्य. एवं बौद्धस्य मधुपदार्थस्य माधुर्यरूपः गुणः नास्ति. अतएव शब्दार्थयोस्तादात्म्ये अङ्गीकृतेऽपि मुखे माधुर्यापत्तिर्वा माधुर्यरसास्वादापत्तिर्वा दाहापत्तिर्वा न भवति. अतएव शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति विकल्पसूत्रं संगच्छते. योगसूत्रेषु इदम् उच्यते शब्दज्ञानानुपाती वस्तुशून्यः विकल्पः. शब्दज्ञानमात्रेण अनुपाती नाम बुद्धौ अनुपतनशीलः. When we hear the term fire, there is something which we experience in our mind. There need not be fire in front of us. वस्तुतः अग्नेः अभावे अपि बुद्धौ किञ्चित् अनुपतति. शब्दज्ञान मात्रेण अनुपाति. बुद्धौ अनुपतनशीलः. वस्तुशून्यः बाह्यार्थरहितः. बाह्यः पदार्थः नास्ति चेदपि बुद्धौ सः अर्थः स्फुरति. विशेषेण कल्प्यते इति विकल्पः. बुद्धिपरिकल्पितः इति तदर्थः. वस्तुतः स एव पदार्थः. That is how we understand everything even in the absence of the external padartha. अतएव एष वन्ध्यासुतो याति खपुष्पकृतशेखरः कूर्मक्षीरचये स्नातः शशशृङ्गधनुर्धरः इति प्रसिद्धः श्लोकः. Okay, so he says एष वन्ध्यासुतो याति खपुष्पकृतशेखरः कूर्मक्षीरचये स्नातः शशशृङ्गधनुर्धरः. कः अर्थः श्लोकस्य? वन्ध्यासुतः. वन्ध्या means a woman who is barren, who does not have children. Vandhyayaha sutaha, the son of a Vandhya, a barren woman. Okay, so if a woman does not have children, obviously what is Vandhya Suta? Padarthaha nasti. There cannot be any Vandhya Suta. If there is a Suta, she is not a Vandhya. If she is a Vandhya, there is no Suta. Tathapi Vandhya Sutaha iti padasya arthastu asmabhihi buddhyate. We do understand the term Vandhya Suta even though the external padartha is non-existent. Evam esha Vandhya Suto yati khapushpa kritashekharah. Khapushpa kritashekharah. Kham nama akashah. Akasha kusumam. So a flower in the skies. So akasha pushpam na bhavati. Ataha akasha pushpam api bahya padartha rahitam.
There is no actual thing such as Khapushpam. Tathapi Khapushpa Krita Shekharaha. Shekharaha nama Shirasaha Abharanam. So an adornment on the head is called Shekhara. So he who is wearing a flower on his head. And what kind of a flower? A sky flower. A flower born in the sky, which is again non-existent. Khapushpa Krita Shekharaha Kurmakshira Chaye Snataha. Snataha, having taken bath in the pond of milk. Kurmakshiram, the turtle's milk. Kurmasya kshiram na bhavati. Kurmaha kshiram na dadati. Kurma is a reptile, so it is only the mammals which produce milk. So there is no kurmakshira. Kurmakshira padarthaha api nasti. Kurmakshira chaye snataha shashashrunga dhanurdharaha. And wearing or holding a bow, dhanuhu, which is made of shashashrungam, the horn of a rabbit. Okay. So shashasya shrungam api na bhavati. So a rabbit will not have horns. So how can he hold a bow made of a rabbit's horns? So as you can see, this is a imaginary shloka where all padarthas are imaginary. Esha vandhyasuto yati khapushpa krita shekharaha Kurmakshirachaye snataha shashashrunga dhanurdharaha chaturshvapi padeshu vandhyasutaha khapushpam kurmakshiram shashashrungam iti sarvepi padarthaha kalpitaha. Imaginary, they do not exist. Tathapi bodhaha bhavati va nava. Do we understand the shloka or not? Katham bhavati iti chet bauddhaha padarthaha. Bauddha padarthasya angikare eva evam shakyate. This is not just this, anything which is imaginary in any language, not just Samskrita. So in say English we speak of say you read any fiction, say fantasy, you read the whole of Harry Potter series. So there are so many things there which are fiction, but we still do understand, even though there is no padartha actually, we do understand what it means. So it is because of the Bauddha padartha. When we hear words, we create a picture in the mind. Even though the padartha exists or not, we can understand things. That is the capacity of the mind. We can understand words which denote things which are non-existent. Okay. That is kalpana, that is vikalpa. Shabda jnananupati vastu shunyaha. Vastutaha padarthaha nasti chedapi shabda jnana matrena yaha arthaha buddhya parikalpitaha buddhyate sayeva vikalpaha. Ityatra vandhyasutadinam bahyartha shunyatvepi. Even though there is no actual padartha, bahyaha padarthaha nasti, तथापि बुद्धि परिकल्पितं वन्ध्यासुत शब्द वाच्यार्थम आदाय अर्थवत्वात् प्रातिपदिकत्वम्. So it is because बुद्धि परिकल्पितः कश्चन अर्थः अस्ति वन्ध्यासुत शब्दस्य, तम् अर्थं स्वीकृत्य अर्थवत्वात् प्रातिपदिकत्वम्. So if you remember प्रातिपदिकम् अर्थवद धातुर प्रत्ययः प्रातिपदिकम्, अर्थवत्वा भावे प्रातिपदिकमेव न भवति. यदि प्रातिपदिकं न भवति तर्हि सुबादि प्रत्ययोत्पत्तिः अपि न भवति. अतः यदि प्रत्ययोत्पत्तिः अस्ति तर्हि अर्थवत्वं भवेत्. नास्ति किल बाह्यपदार्थः, कथमस्य अर्थवत्वम् इति चेत् बौद्धः एव अर्थः स्वीकरणीयः. नो चेत् प्रातिपदिकत्वम् अपि न स्यात्. प्रातिपदिकत्वाभावे स्वाद्युत्पत्तिः नास्ति, तथा च पदत्वम् अपि न भवति. We cannot have such words at all, but we do have thousands of such words which do not have a bahya padartha. So to account for it, everywhere we take it is the Bauddha padartha which has tadatmya with the shabda. Okay. Sphotatmakasya shabdasya Bauddhena arthena tadatmyam eva siddhante svikriyate natu bahya padarthena tadatmyam. वन्ध्यासुतादीनां बाह्यार्थ शून्यत्वे अपि बुद्धि परिकल्पितं वन्ध्यासुत शब्द वाच्यार्थम् आदाय अर्थवत्वात् प्रातिपदिकत्वम्. अन्यथा अर्थवत्वाभावेन प्रातिपदिकत्वाभावात् स्वाद्युत्पत्तिः न स्यात्. यत्तु शशशृङ्गम् इत्यत्र शृङ्गे शशीयत्वभ्रमः इति तार्किकैरुक्तम्. तार्किकाः बौद्धं पदार्थं नाङ्गीकुर्वन्ति. ते किं वदन्ति, शशशृङ्गम् इत्यत्र ज्ञानं भवति, बोधः अस्ति,
किन्तु सः प्रमा न निश्चयज्ञानं न अपि तु भ्रमः शृङ्गे शशीयत्व भ्रमः शृङ्गपदार्थः अस्ति so there is a padartha called shringa तत्र शशीयत्व भ्रमः शशीयं नाम शशसम्बद्धम् इदं शृङ्गं शशसम्बद्धम् इत्येवं भ्रमः भ्रमज्ञानं न तु निश्चितज्ञानम् इति तार्किकैः उच्यते यत्र यत्र बाह्यपदार्थः नास्ति यथा क्षीरम् अस्ति बाह्यपदार्थः विद्यते तत्र कूर्मत्व भ्रमः सो इदम् अन्यस्य कस्यचित् क्षीरं तत्र कूर्मत्व भ्रमः इत्येवं बौद्धः पदार्थः यत्र यत्र वस्तुतः पदार्थः नास्ति तत्र सर्वत्र भ्रमज्ञानम् इति तार्किकैः उच्यते तत्तु न शक्यते वै भ्रमः नाम कः इति चेत् स्वोत्तरवर्ति ज्ञान बाध्यत्वं भ्रमत्वं we decide something is bhrama okay only when there is badhaka okay when that jnana is known to be wrong by a different jnana yatha rajjau sarpabhrantihi ityuchyate ratrau kadachit rajjuh क्वचित् दृष्टः so torane lambamana pushpasrak so there is a garland on the door so we think it there is a brahmajnana that it is a serpent यदा तु दीपज्वालनेन तत् सा पुष्पमाला दृश्यते तदैव ओ मया यत् सर्पः इति यत् चिन्तितं सः भ्रमः इति तदैव ज्ञायते स्व उत्तरवर्ति ज्ञान बाध्यत्वं भ्रमत्वं यदि न ज्ञायते यदि ज्ञानस्य बाधः न भवति तर्हि सः भ्रमः इत्यपि वक्तुं न शक्यते if you do not see say there is a rajju okay you think it as a sarpa at night okay you go home thinking it is a serpent so the next day morning if you see the rajju in that place the rope in that place then you realize that what you thought the previous day was a bhrama if you don't see somebody has taken away that rope then what do you think you will keep thinking that there was a snake if there is no badhaka for it it cannot be called a bhrama badhakatvam asti chedeva tasya bhramatvam iti jnayate so unless there is another jnana which proves that this jnana was wrong it cannot be treated as bhrama so idanim atrapi shringe yadi shashiyatva bhramaha तर्हि शशशब्दवाच्य जन्तु दर्शन रूप बाधे सति यदा तु वस्तुतः शशस्य दर्शनं भवति शशशब्दवाच्य जन्तुः शशशब्दवाच्यः यः जन्तुः शशः तस्य दर्शनं यदा भवति तदा बाधः तस्य शृङ्गं नास्ति you see that there is no shringa for the shasha अतः शशस्य शृङ्गम् अस्ति इति ज्ञानं बाधितं तदैव तस्य भ्रमः इत्युच्यते दर्शनरूप बाधे सति शशशृङ्गं नास्ति इति वाक्ये तदा किं ज्ञानं भवति ओहो शशस्य शृङ्गं न भवति शशशृङ्गम् इति नास्ति इति वाक्ये शशशृङ्गम् इत्यस्य प्रातिपदिकत्व अनापत्तेः you cannot use this vakya because when you are saying shashashrungam nasti you have already realized that there is no such thing as shashashrunga padarthah nasti तथा च अर्थवत्वा भावात् प्रातिपदिकत्वं न स्यात् शशशृङ्गं नास्ति इति वाक्ये शशशृङ्गम् इत्यस्य प्रातिपदिकत्व अनापत्तेः अतः भ्रमः इति वक्तुं न शक्यते ओके अतः बौद्धः यः पदार्थः तेन सह स्फोटरूपस्य शब्दस्य तादात्म्यम् अङ्गीकर्तव्यम् इति siddhantah okay so the next sentence does not belong to this discussion so this discussion was about the tadatmya shabdarthayoh tadatmyam ityuktam tadatmya pratipadakani kanichana udaharanani pradarshitani yatha artham vadati artham shrunoti ityadini evam om ityekaksharam brahma वृद्धिरादैच इत्यादिषु शब्दार्थयोः तादात्म्य व्यवहारः स्पष्टं दृश्यते तादात्म्यं नाम किं तद्भिन्नत्वे सति तद् अभेदेन प्रतीयमानत्वम् इति भेदाभेद समनीयत्वम् यत्र भेदः अस्ति अभेदोऽपि अस्ति भेदः वास्तविकः अभेदः अध्यस्तः यत्तु तार्किकाः
तार्किकानां तत्र आपत्तिः शब्दार्थयोस्तादात्म्य स्वीकारे मधुशब्दोच्चारणे माधुर्यरसास्वादापत्तिः वह्निशब्दोच्चारणे राहापत्तिः इति तन्न किमर्थं द्वेधा समाधानम् उच्यते एकं तु वस्तुतः भेदः अभेदः अध्यस्तः अतः न भवति इति एकं समाधानं द्वितीयं तु बाह्यपदार्थेन तादात्म्यं न प्रतिपाद्यते अपि तु बौद्धपदार्थेन तादात्म्यं बौद्धस्य पदार्थस्य सत्त्वे किं प्रमाणं बोधः जायते यत्र बाह्यपदार्थः नास्ति तत्रापि बोधः जायते तस्यापि अर्थवत्वात् प्रातिपदिकत्वम् अस्ति तन्निमित्तानि कार्याणि क्रियन्ते इत्यतः शब्दार्थयोस्तादात्म्यम् अङ्गीकर्तव्यम् भ्रमेण निर्वाहः न भवति शृङ्गे शशीयत्वभ्रमः इत्यादि भ्रमज्ञानेन निर्वाहः न भवति बाधे सति अर्थवत्वं न भवति तेषां पदानां च प्रातिपदिकत्वं न स्यात् इति प्रतिपादितम् एनी क्वेश्चन्स सो फार इन तादात्म्य और बौद्ध पदार्थ अस्तु अग्रे गच्छामः इदानीं प्रश्नः शब्दार्थयोः तादात्म्यं पदपदार्थसम्बन्धः शक्तिः इति स्वीकृतं तत्र बहवः शब्दाः सन्ति ये नानार्थकाः यथा हरिः इति शब्दः कदाचित् विष्णुं बोधयति कदाचित् सिंहं बोधयति कदाचित् वानरं बोधयति कदाचित् इन्द्रं बोधयति कदाचित् अश्वं बोधयति एवं बहवः अर्थाः सन्ति हरिशब्दस्य तत्र सर्वे ते शब्दाः भिन्नाः वा एकः शब्दः नानार्थकः इति वा अथवा प्रत्येकम् अर्थस्य शब्दः भिन्नः इति वा उभयथापि व्यवहारः दृश्यते तत्र किं युक्तम् इति प्रश्नः तत्र वदति अर्थपदयोः तादात्म्यात् तत्तदर्थ तादात्म्यापन्नः शब्दः भिन्नः इति हेतोः अर्थभेदात् शब्दभेदः इति व्यवहारः अर्थभेदात् शब्दभेदः इति अस्ति सो यावन्तः अर्थाः शब्दस्य तावन्तः शब्दाः प्रत्यर्थं शब्दः भिन्नः इत्यस्ति तत् कथम् अर्थपदयोस्तादात्म्यात् तादात्म्यमस्ति इति अङ्गीकृतं तत्तदर्थतादात्म्यापन्नः शब्दः भिन्नः विष्णुपदार्थतादात्म्यापन्नः हरिशब्दः भिन्नः वानरपदार्थतादात्म्यापन्नः हरिशब्दः भिन्नः सिंहपदार्थतादात्म्यापन्नः हरिशब्दः भिन्नः इत्येवम् अर्थभेदात् शब्दभेदः यत्र यावन्तः अर्थाः तावन्तः शब्दाः इति तु सत्यं तेन अर्थेन सह तस्य शब्दस्य तादात्म्यम् इति समान आकारमात्रेण तु किन्तु द्रष्टुं सर्वत्र आकारः समानः नाम हकारोत्तर अकारोत्तर रेफोत्तर इकारोत्तर विसर्गः हरिः इत्येवं समान आकारः नाम आनुपूर्वी वर्णानां क्रमः समान आकारमात्रेण तु एकोऽयं शब्दः बह्वर्थः इति व्यवहारः सर्वेषाम् एतेषां हरिशब्दानां वस्तुतः भिन्नानामपि तत्तदर्थतादात्म्यापन्नानां सर्वेषां हरिशब्दानां वस्तुतः भेदे अपि समान आकारमात्रेण सर्वत्र वर्णानुपूर्वी अभिन्ना इत्यतः एकोऽयं शब्दः बह्वर्थः इति व्यवहारः अत एव एकः हरिशब्दः नानार्थकः इति व्यवहारः अस्ति वस्तुतः तत्तदर्थतादात्म्येन तत्तच्छब्दः भिन्न एव इति व्यवस्था सा च शक्तिः साधुषु इव अपभ्रंशेष्वपि गो इति शब्दः विद्यते गोवाचकः गौः इति रूपं तस्य बहवः अपभ्रंशाः नाम असाधवः सो दे आर what you call wrong usages or usages which are not accepted by grammar, not grammatically correct.
यथा गावी इत्युच्यते अथवा गोता इत्युच्यते। एते शब्दाः व्याकरणनियमबाह्याः तथापि तस्मिन् अर्थे प्रयुज्यन्ते। गो इत्यर्थे केनचित् गावी इति प्रयुज्यते। तत्र शक्तिः अस्ति वा न वा, अपभ्रंशेषु शक्तिः विद्यते वा न वा इति प्रश्नः। तत्र तार्किकाणां मते साधुशब्दाः एव वाचकाः, अपभ्रंशेषु शक्तिः नास्ति इति तार्किकमतम्। वैयाकरणानां मते तु अपभ्रंशेष्वपि शक्तिः विद्यते। सा च शक्तिः साधुषु इव अपभ्रंशेष्वपि शक्तिग्राहकशिरोमणेः व्यवहारस्य तुल्यत्वात्। व्यवहारः दृश्यते, यथा इयङ्गौः इत्युच्यते तथैव इयङ्गावी इत्यादि व्यवहारः दृश्यते। व्यवहारश्च शक्तिग्राहकशिरोमणिः। द अल्टिमेट टूल फॉर अंडरस्टैंडिंग शक्ति इज व्यवहार। तत्र शक्तिग्राहकाः इति एकः श्लोकः प्रसिद्धः। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति श्लोकः। तत्र शक्तिग्रहः कथं भवति? हाउ डू वी अंडरस्टैंड द मीनिंग ऑफ अ वर्ड? सो एन अननोन वर्ड, a word of which we do not know a meaning, कथं भवति तस्य शक्तिग्रहः? अस्य पदस्य अयमर्थः इति कथं ज्ञायते? व्याकरणात् ज्ञायते। So from Vyakarana, the sutras which give particular meanings, you understand the meaning of a word. यथा भावार्थे क्तिन् प्रत्ययः उच्यते, तर्हि कृतिः इत्यत्र क्तिन् प्रत्ययः। कः अर्थः? भावः नाम क्रिया, action इत्येव अर्थः। एवं गतिः नाम गमनं, the act of going इत्येवं क्रिया एव अर्थः इति व्याकरणात् ज्ञायते। व्याकरणे अर्थेन सह यत्र विधानं प्रत्ययादीनां विधानं भवति तत्र व्याकरणात् शक्तिग्रहः भवति। उपमानात्, सादृश्यज्ञानात्, यथा गोसदृशः गवयः। गवयः इति कश्चित् शब्दः, तस्य कः पदार्थः इति यदा न ज्ञायते, गोसदृशः, so it is something similar to a cow इत्येवं उपमानात् शक्तिग्रहः भवति। कोशात्, कोशे हरिशब्दस्य एवमेवम् अर्थाः इति यत्र दीयते तत् स्मरणात् भवति। आप्तवाक्यात्, कश्चिदाप्तः अयं गवयः इति कथयति चेत् तेन गवयपदार्थज्ञानं भवति। व्यवहारतः, व्यवहारे यत्र वयं पश्यामः तत्र व्यवहारात् ज्ञानं भवति। वाक्यस्य शेषात्, सो an unsaid part of a sentence, वाक्ये किञ्चित् उच्यते किञ्चित् अनुच्यते, तेन वाक्यशेषात् भवति। विवृतेः, विवरणं, यथा पाचकः इत्युच्यते, पाचकः नाम कः? यः पाकं करोति सः पाचकः इति विवरणं यत्र दीयते तेन ज्ञायते। सिद्धपदस्य सान्निध्यतः, एकं पदं यद् ज्ञायते, सिद्धं पदं, ज्ञातं यत् पदं, तस्य साहचर्यात् तत्समीपस्य अन्यस्य पदस्यापि ज्ञानं भवति इत्येवं अष्टौ शक्तिग्राहक उपायाः कीर्तिताः। So there are 8 ways of understanding a word, shaktigraha. Okay, so vyakarana, upamana, kosha, aptavakya, vyavahara, vakyashesha, vivriti and siddhapadasya sannidhyam. तत्र एतेषु अष्टस्वपि व्यवहारः शक्तिग्राहक शिरोमणिः. The most important of these is व्यवहार, actual usage. अस्मिन् अर्थे अयं शब्दः प्रयुक्तः। यथा पूर्वमपि कदाचित् उक्तं, बालः कश्चित् पश्यति, घटम् आनय इति केनचित् वृद्धेन, वृद्ध here does not mean a old man, it means elders. So he sees other people, somebody saying ghatam anaya and somebody else bringing the pot, somebody saying ghatam naya and somebody taking away the pot. So by this he associates the word ghata with the ghata padartha. That is the most natural way of understanding, especially when the language is vyavaharika. Okay, when it is a spoken language, that is how children learn or pick up their language, by vyavahara. Ataha shaktigrahaka shiromanihi nama vyavaharah. Vyavaharasya tulyatvat. Vyavaharastu yatha sadhu shabdanam drishyate tathaiva apabhramshanam api drishyate. Ataha
शक्तिः यथा साधुषु तथा अपभ्रंशेषु असाधुषु शब्देष्वपि शक्तिस्तु विद्यते एव इति वैयाकरणसिद्धान्तः। व्यवहारदर्शनेन च पूर्वजन्मानुभूतशक्तिस्मरणम् अपि च एषः शक्तिग्रहः इति यद्यदुच्यते तेन सर्वेण किम् अपूर्वः शक्तिग्रहः न अपि तु पूर्वजन्मानुभूतशक्तिस्मरणम् इत्यपि नागेशस्य सिद्धान्तः। अत एव बालानां तिरश्चां च अन्वयबोधः। तेनैव कारणेन बालानां ये बालाः अत्यन्तं लघु शिशवः तिरश्चां च तिरश्चां नाम प्राणिनः पक्षिणः वा इदानीं शुनकाः अवगच्छन्ति. So what we say, there is a certain amount of understanding even in birds or trained dogs or cats or birds etc. Nahi tesham tadaiva tatsambhavah. Tadaiva nama yada tesham bodhah bhavati tadaiva tasya shaktigrahasya sambhavah nasti. Kaha arthah? Vyavahara darshanam udbodhaka vidhaya smarakameva iti laghavam. Saying the Vyavahara Darshana or the other ways of Shakti Graha are all Smarakam. Purvam Nyatayaha Shaktehe Smarakam iti Laghavam. Jivana Adrishtameva Udbodhakam ityarthaha. Asmin Janmani Nutanataya Syat Kintu Purvasmin Janmani Jnatasya Smaranam. Purva Janmanubhuta Smarana Svikara Deva Anyatha इष्ट साधनता ज्ञानाभावात् स्तनपानादौ प्रवृत्तिर्न स्यात्. पूर्व जन्मानुभूत ज्ञानस्य स्मरणं भवति इति अस्वीकारे इष्ट साधनता ज्ञानाभावात् स्तनपानादौ प्रवृत्तिर्न स्यात्. शिशूनां नवजातानामपि शिशूनां स्तनपाने प्रवृत्तिः दृश्यते. in drinking milk. इष्ट साधनता ज्ञानाभावः. So there are different things which are required for pravritti. For somebody to undertake some task, there are three things required. One of these is ishta sadhanata. This task will help me achieve whatever I want to achieve. Tad jnanam nasti chet kopi karye na pravartate iti siddhantah. Shishunam tu tad jnanam na bhavati. Tathapi stanapanadishu pravartante. Katham pravartante? Purva janmanabhuta smarana svikarad iti kathyate. पश्वादीनां जडप्रायाणां प्रतिनियत जात्यनुसारेणैव नियतैव काचित् प्रतिभा बोध्यते. So there are some things which we term or today's science terms as instinct. Okay, there are some instinctive behaviors which are specific for each species. Okay, so the science today's what we call the science or animal behavior also classifies learning as instinctive learning and acquired learning. Okay, so some jnana is acquired whereas some is instinctive. So what we call as, what they call as instinctive, we call as purva janmanubhutasya smaranam iti. Okay, ataha teshanam api anadi vasanaiva bijam. So this anadi vasana is nothing but instinct. Sa anadihi. So it is a not something which has started just now. Anadivasanaiva bijam. Tadaiva nama adyabodhakale eva shaktigraha sambhavaha. Atayeva sarvatra purva vyavaharadina purvam vyavaharadarsanena cha purvajanmanubhuta shaktismaranam. Atayeva balanam tirashchancha anvayabodhaha. Nahi tesham tadaiva tatsambhavaha. यत्तु तार्किकाः अत्र तार्किकैः किमुच्यते असाधु शब्देन साधु स्मरणद्वारा अर्थबोधः. So तार्किकानां मते असाधु शब्देषु शक्तिः नास्ति. They do not have any inherent capacity to convey meaning. तथापि बोधस्तु भवति. कथं भवति? साधु स्मरणद्वारा. So by connecting it and by remembering the correct word or साधु शब्द, साधु शब्द स्मरण द्वारा अर्थबोधः इत्याहुः तन्न. साधु स्मरणं विनापि बोध अनुभवात्. ये तु साधु शब्दं न स्मरन्ति तेषामपि बोधः भवति. साधु स्मरणं विनापि बोध अनुभवात् तद्वाचक साधु शब्दं अजानतां बोध अनापत्तेश्च.
अपि च यदि एवम् अङ्गीक्रियते साधुस्मरणद्वारा अर्थबोधः इति, यः तु साधुशब्दं न जानाति, मया कश्चित् शब्दः ज्ञातः, स एव साधुः इति अहं चिन्तयामि, तेन अर्थबोधः अपि भवति। यद्यपि अहं साधुशब्दं न जानीयाम्, even without knowing the correct word, it is possible to understand it. You have learnt it wrong. वाचक साधुशब्दम् अजानतां बोध अनापत्तेश्च न च शक्तिभ्रमात् बोधः असाधुशब्देषु इति वाच्यम् निस्सन्देह प्रत्ययस्य बाधकं विना भ्रमत्व अयोगात्. So तार्किक मते द्वेधा बोधः. We see that in this one moment. Okay. तार्किकाः केवलेषु साधुषु शब्देषु शक्तिं स्वीकुर्वन्ति, असाधुशब्दैः बोधविषये प्रकारद्वयं प्रतिपादयन्ति. सो असाधुभिः शब्दैः कथं बोधः भवति इत्यत्र प्रकारद्वयं तार्किकैः कथ्यते. यदा व्युत्पन्नाः असाधुशब्दान् शृण्वन्ति, व्युत्पन्नाः नाम येषां साधुशब्दज्ञानं वर्तते, ते यदा असाधुशब्दान् शृण्वन्ति तदा ते तेषां साधुशब्दान् संस्मृत्य बोधं कुर्वन्ति. यथा कश्चित् व्युत्पन्नः गावी इति शृणोति, तदा गोशब्दस्मरणपूर्वकं तस्य बोधः भवति. एवञ्च तेषां बोधः साधुशब्दस्मरणद्वारा. यदा च अव्युत्पन्नाः अज्ञाः, येषां साधुशब्दज्ञानं नास्ति, ते असाधून् शब्दान् शृण्वन्ति, तदा ते शक्तिभ्रमात् बोधं कुर्वन्ति. तेषु तु शक्तेः भ्रमः. So it is a delusory knowledge that this word means this. वस्तुतः तस् शक्तेः अभावे अपि भ्रमः इति उच्यते. तत्र न च शक्तिभ्रमात् बोधः असाधुशब्देषु इति वाच्यं निस्सन्देह प्रत्ययस्य बाधकं विना भ्रमत्व अयोगात्. यथा पूर्वमपि प्रतिपादितं, स्व उत्तरवर्ति ज्ञान बाध्यत्वम् एव भ्रमत्वम्. So something can be classified as bhrama only when there is a badhaka jnana. Okay, so where there is something known which will prove that the earlier knowledge was wrong. Ye tu na janantyeva tesham badhaha nastyeva. There is no badhaka. Those who have heard only the prayoga of gavi will always think that the word gavi will mean this. There is no badhaka jnana. बाधकं विना भ्रमत्व अयोगात्. तेषां निस्सन्देहेन ज्ञानं तु जायते, गावी शब्दस्य अयमर्थः इति, बाधकमपि नास्ति, तथा सति भ्रमत्वम् इति न युज्यते. अतः साधुस्मरणद्वारा अर्थबोधः इति वा भ्रमज्ञानम् इति वा न युज्यते. वस्तुतस्तु यथा साधुशब्देषु शक्तिः तथा अपभ्रंशेषु असाधुषु शब्देषु अपि शक्तिः अस्त्येव. अत एव स्त्रीशूद्रबालादीनाम् उच्चारिते अत्र, this is page number 12 and the next page in this PDF is 14. Okay, the page 13 is missing from the scan. So that page is I have typed it, I'll correct it. So this is the missing moola. Okay, page 13. अतएव स्त्री शूद्र बालादीनाम् उच्चारिते साधौ अर्थसंशये तद् अपभ्रंशेन अर्थनिर्णयः. यत्र केचित् संस्कृतवाक्यं प्रयुञ्जते. So remember, this was written by Nagesha Bhatta in the 17th century or the 18th century, where Samskrita was not as universal as it was earlier. Ataha stri shudra baladinam. So whether it was women or shudras or children who did not know Samskrita, tesham उच्चारिते साधौ अर्थसंशये. यदा अन्यः कश्चित् संस्कृतज्ञः कञ्चित् पदं प्रयुङ्क्ते, साधुशब्दं प्रयुङ्क्ते, तत्र अर्थसंशये, कः अर्थः इति संशये अपभ्रंशेन अर्थनिर्णयः. अपभ्रंशम् अथवा असाधुरूपं प्रयुज्यैव अर्थबोधः कर्तुं शक्यः. When, I mean, this is just upalakshana, whether it is Sri Shudra, Bala, etc. So those who do not know the sadhu shabda, tesham sadhu shabde ucharite sandehotpattihi bhavati. So they might
get a doubt as to the meaning when the actual word is used, and the meaning might get clarified when the apabhramsha is used. For those who know only the apabhramsha, tesham apabhramshadeva arthabodhaha bhavati. साधु शब्दे प्रयुक्तिते अर्थ संशये सति अपि अपभ्रंशेन अर्थनिर्णयः भवति. एतत्तु यदि भ्रमत्वम् इति भवति तर्हि असाधुशब्देन अर्थनिर्णयः, भ्रमज्ञानेन निश्चयज्ञानस्य उत्पत्तिः न स्यात्. एवं च तार्किकप्रतिपादितं साधुशब्दस्मरणद्वारा अर्थबोधः इति वा अथवा भ्रमज्ञानम् इति वा न युज्यते. अत एव समानायाम् अर्थावगतौ शब्दैश्च अपशब्दैश्च शास्त्रेण धर्मनियमः इति महाभाष्ये पस्पशाह्निके. So in the first anhika of the Mahabhashya they discuss समानायाम् अर्थावगतौ शब्दैश्च अपशब्दैश्च, ये शब्दाः सन्ति साधु शब्दाः तैः अर्थावगतिः, अपशब्दैः ये अपभ्रंशाः अथवा असाधु शब्दाः इति व्याकरणेन उच्यते तैश्च समानायाम् अर्थावगतौ, अर्थस्य बोधस्तु समानः. So whether they use the correct words or the wrong words, the अर्थबोध is the same. तर्हि शास्त्रं किमर्थं, किमर्थं व्याकरणशास्त्रेण एते साधुशब्दाः एते असाधुशब्दाः इत्युच्यते. शास्त्रेण धर्मनियमः, धर्मस्य अभ्युदयस्य शब्दप्रयोगेण धर्मः अथवा अभ्युदयः सिद्ध्यति. अपशब्दप्रयोगे धर्मोत्पादनं नास्ति इति शास्त्रेण धर्मनियमः क्रियते इत्येव महाभाष्यं. न तु असाधुशब्दैः अर्थः नावगम्यते इति नास्ति. So doshayuktam yadi likhanti, even though you see a page of Samskrita which is full of mistakes, you will still be able to understand it. So it is very rare that there are some cases where the apabhramsha might not be, I mean, if it is too full of mistakes, it might affect comprehension. But other than that, arthavagatistu bhavati. You do see, I mean, in Facebook or WhatsApp, you see messages where, say English, so many of the letters are replaced by some numbers, like, I mean, E is all replaced by 3 and so on. So they say, I mean, you will still be able to read it and understand it. So comprehension is not directly dependent on all words being used or all words being correct. Okay. So even though there are several words missing or several letters missing, you will be able to get the word and understand. Okay. So understanding, even though it is dependent on words, it is not actually fully dependent on completely correct words. Okay. So शब्दैश्च अपशब्दैश्च अर्थावगतौ समानायां शास्त्रेण धर्मनियमः इति भाष्यम्. वाचकत्वा विशेषेपि नियमः पुण्यपापयोः इति हरिकारिका च संगच्छते. भर्तृहरेः वाक्यपदीयेऽपि उच्यते वाचकत्व अविशेषेऽपि. वाचकत्वं तु साधुशब्दानामपि अस्ति अपभ्रंशानामपि अस्ति, अविशेषः उभयत्रापि वाचकत्वम् अस्ति. तथापि पुण्यपापयोर्नियमः अर्थात् धर्मनियमः साधुशब्दप्रयोगेण धर्मः इति अस्माकं सिद्धान्तः. अत एव आर्यं लेच्छाधिकरणं संगच्छते. आर्यं लेच्छाधिकरणम् इति मीमांसायाम् अस्ति. मीमांसाधिकरणं तत्र हि यद्यपि आर्याः यवशब्दं दीर्घशूके प्रयुञ्जते, म्लेच्छास्तु प्रियङ्गौ प्रयुञ्जते, तमेव च बुध्यन्ते, तथापि आर्यप्रसिद्धेः बलवत्वात् वेदे दीर्घशूकपरतैव इति सिद्धान्तितम्. So there is a Aryam Lechadikarana in the Mimamsa where they try to understand the meaning of Yava. Yava Shabdaha Vede Prayuktaha Tasya Kaha Arthaha iti Tatra Vicharaha Kriyate. Tatra hi Aryaha ye Aryavartanivasinaha Aryaha te Yava Shabdam Dirghashuke Prayunjate. So it's a kind of plant which has Dirghashuka. Okay, Yava is a dhanya, it's a cereal which has a long needle shaped edges. It's a particular kind of dhanya. It is just a second.
It is the barley. The barley corn is called yava. Okay, so that is the meaning which is understood in the Aryavarta. That is the regional thing where the Vedas are used. Yet mlechas tu priyangau prayunjate, whereas the mlechas, that is the external invaders, we know what is the mlecha. Te tu priyangu. Priyangu is another kind of plant which is called a long pepper. Okay, so tasmin arthe yava shabdam prayunjate tameva cha budhyante. प्रियंगु शब्देनां म्लेच्छानां क्षम्यतां यवशब्देनां म्लेच्छानां प्रियंगुबोधः भवति आर्याणां तु दीर्घशूकस्य बोधः भवति तत्र वेदे दीर्घशूकपरतैव इति सिद्धान्तितं वेदे यत्र यवशब्दः प्रयुक्तः तत्र कः अर्थः स्वीकरणीयः इति कश्चित् विचारः मीमांसायां क्रियते तथापि आर्यप्रसिद्धेः बलवत्वात् वेदे दीर्घशूकपरतैव इति सिद्धान्तितम्. So that is the siddhanta of the Aryamlecchadikarana in the Mimamsa. Tavatu, tava nama tarkikasya ye अपशब्दानां किं शक्तित्वम् एव नाङ्गीकुर्वन्ति तेषां म्लेच्छबोधस्य शक्तिभ्रममूलकत्वेन तेषां मते किं वक्तव्यं म्लेच्छैः यवशब्दात् प्रियङ्गुबोधः भ्रममूलकः न तु वास्तविकः यतोहि तस्मिन् अर्थे शक्तिः नास्ति अतः शक्तिभ्रमः इति वक्तव्यं शक्तिभ्रममूलकत्वेन भ्रान्तिविषयरजतज्ञानस्य इव म्लेच्छप्रसिद्धेः वस्तु असाधकतया यथा शुक्तौ रजतज्ञानं भ्रममूलकं तस्य वस्तु असाधकं तस्य रजते यत् कार्यं क्रियते तत् साधकत्वं तु भ्रमज्ञानस्य नास्ति एवमेव म्लेच्छप्रसिद्धेः वस्तु असाधकतया आर्यं म्लेच्छप्रसिद्ध्योः कस्याः बलवत्वम् इति विचारासङ्गतिः स्पष्टव्या. So if it is actually derived from Brahma, there would not even need to be a vichara trying to see whether the meaning as interpreted by Aryas is correct or the Mlecha interpretation is correct. If both interpretations are valid, then only you can discuss what is the interpretation in this context. Okay, if one of the interpretations is not valid at all, then why would you be discussing if this is stronger or that is better? Okay, अतः आर्यम्लेच्छप्रसिद्ध्योः कस्याः बलवत्वम् इति विचारस्य असङ्गतिः स्पष्टमेव. So this the vichara itself would not have been there. So vicharah अस्ति इत्यतः यत्र यत्र बोधः जायते तत्र सर्वत्र शक्तिः अस्त्येव. So in all such cases we do have shakti. शक्तिस्तु यथा साधुशब्देषु तथा च अपशब्देषु अस्ति. तर्हि साधुत्वं नाम किम्? साधुत्वं च व्याकरण अन्वाख्येयत्वं पुण्यजनकतावच्छेदकधर्मवत्वं वा. तर्हि साधुत्वं नाम किम्? व्याकरण अन्वाख्येयत्वं व्याकरणेन अन्वाख्यातुं योग्यत्वं. So that which can be analyzed according to the principles of व्याकरण. सः शब्दः साधुः अथवा पुण्यजनकतावच्छेदक धर्मवत्वं पुण्यजनकत्वं पुण्यजनकत्वरूपः धर्मसाधनरूपः धर्मः यस्मिन् येषु शब्देषु भवति ते साधुशब्दाः तद्भिन्नम् असाधुत्वम्. So the classification of sadhu and asadhu is not based on meaning. We are not saying that only sadhu shabdas convey meaning and apashabdas do not convey meaning. Ubhayoho vachakatvam asti arthabodhakatvam api asti. Kintu साधु शब्दाः व्याकरणेन अन्वाख्यातुं योग्याः पुण्यञ्च जनयन्ति पुण्यजनकतावच्छेदकधर्मवत्वं तेषाम् अस्ति असाधु शब्दानां तु एतन्नास्ति इत्येव विशेषः न तु अर्थबोधे कश्चित् विशेषः. सो अत्र स्थगयामः. एनी क्वेश्चन्स्?
अद्य यदधीतं तत् संक्षिप्तरूपेण पश्यामः। तादात्म्यम् इति दृष्टं। तादात्म्यं सम्बन्धः तेन शक्तिः अनुमीयते। तत्र तादात्म्यस्य निरूपकतया यः अर्थः अस्ति सः शक्यः इत्युच्यते। आश्रयत्वेन विशिष्टं पदम् अथवा शब्दः शक्तः। एवं शक्तं पदं शक्यः अर्थः सम्बन्धः शक्तिः इति। शब्दार्थयोः तादात्म्ये उदाहरणानि दृष्टानि। यथा श्लोकं शृणोति अर्थं शृणोति इति अर्थस्य शृणोति इत्यवा अर्थं वदति इति वा व्यवहारः। ओम् इति एकाक्षरं ब्रह्म शब्दस्य अर्थस्य च समानाधिकरण्येन निर्देशः। रामेति द्व्यक्षरं नाम मानभङ्गः पिनाकिनः इत्यादि व्यवहारेण शब्दार्थयोः तादात्म्यं ज्ञायते। तादात्म्यं नाम किं? तद् भिन्नत्वे सति तद् अभेदत्वेन प्रतीयमानत्वं तादात्म्यं। भिन्नत्वे सति अभेदत्वेन प्रतीयमानत्वं. So that appears as abhinna even though it is actually bhinna. भेदाभेदः भेदाभेद समनीयतम् इति। तत्र भेदः वास्तविकः अभेदः अध्यस्तः। वस्तुतः भेदः विद्यते, अभेदः प्रतीयते। तादात्म्यस्वीकारे तार्किकाणाम् आक्षेपः। यथा वह्निशब्दोच्चारणे मुखे दाहापत्तिः इति तस्य अयुक्तत्वं। कुतः? भेदाभेदस्वीकारात् अभेदः वास्तविकः न इत्यतः सा आपत्तिः न भवति। किञ्च वस्तुतः बौद्धः पदार्थः एव शक्यः, स्फोटश्च वाचकः, तयोरेव तादात्म्यम् अङ्गीक्रियते न तु बाह्यपदार्थस्य। अतएव शशशृङ्गादीनाम् अर्थवत्वात् प्रातिपदिकत्वम्। यद्यपि बाह्यपदार्थः नास्त्येव तथापि बौद्धम् अर्थवत्वं स्वीकृत्य अर्थवत्वात् प्रातिपदिकत्वं स्वाद्युत्पत्तिः इत्यादि भवति। अर्थभेदात् शब्दभेदः इत्युच्यते। तत्तदर्थतादात्म्यापन्नः शब्दः भिन्नः इत्यतः यावन्तः अर्थाः तावन्तः भिन्नाः शब्दाः इति। समान आकारमात्राधारेण एकः शब्दः बह्वर्थः इति उभयथापि व्यवहारः दृश्यते। किञ्च अपभ्रंशेष्वपि शक्तिः वैयाकरणसम्मता। अपभ्रंशाः अपि वाचकाः। अपभ्रंशेषु साधुशब्दस्मरणद्वारा भ्रमाद्वा अर्थबोधः इति तार्किकमतं निराकृतम्। यतोहि साधुशब्दस्मरणं विनापि बोधः भवति। भ्रमः इति यदि अङ्गीक्रियते बाधकज्ञानं विना भ्रमत्वम् अयुक्तं। किञ्च भ्रमज्ञानस्य निश्चयज्ञानसिद्धिः। यथा कदाचित् संशये उत्पन्ने अपभ्रंशद्वारा निश्चयः भवति, अर्थनिश्चयः। अतः यदि भ्रमः तर्हि तादृशं न युज्यते इत्यतः तार्किकमतं निराकृतम्। अग्रे शक्तेः प्रभेदाः उच्यन्ते। अग्रिमवर्गे पश्यामः। Okay. So any questions? बुधवासरे अग्रिमः पाठः। येन शिवन्नत्वा हि नागेशे नानिन्द्या परमा लघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। धन्यवादाः।